कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्माते सङ्गोस्त्वकर्मणि मा कर्मफलहेतुर्भूर्माते सङ्गोस्त्वकर्मणि देवराजसेव्यमान पावनाङ्घ्रि पङ्कजं व्याळयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवाब्धि तारकं परं नीलकण्ठभीषितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे विलासान शिवुनि नाट्यान ढं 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 ढमरुकमै यमुनि पाशान मार्कण्डेयुडवै चेतमवरा प्रलयकालान विलय पवनालु प्राणनादान तीतु गमकालु शोधिंचि ग्रहिंचि हुतवाह गमनालु गुरुतु नोंदि स्वर्गति नोंदर मारदु मीरातरा रासिंदि विधातरा देवराजसेव्यमान पावनाङ्घ्रि पङ्कजं व्याळयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे परमसोपान मार्गभेदान भूतमयि भुजगमिदुरगुरा अतः पाताल शल्यपुरि जेचुरा पञ्चभूताले विधिकि साक्षालु अरुण किरणाले रुधिर कवनालु पञ्चभूताले विधिकि साक्षालु अरुण किरणाले रुधिर कवनालु कालगमनानि काल विलासानि मिथुल तोड अवरोधिंचर मारदु मीरातरा रासिंदि विधातरा शूलटङ्कपाशदण्डपाणिमादिकारणम् श्यामकायमादिदेवमक्षरम् निरामयम् भीमविक्रमम् प्रभुम् विचित्रताण्डवप्रियम् काशिकापुराधिनाथ कालभैरवं भजे लैट् मार्चुदाम् लैट् पेट्ना रावट्लेदे जोगि एमैना प्राब्लमा ఏమైంటుందమ్మా ఏం చేస్తున్నారా ఇక్కడ ట్యూబ్లైట్ రిపేర్ చేపిస్తున్నా సార్ ప్రాబ్లం లైట్లో కాదురా స్విచ్ లో ఉంది గోపాలరా వీలరా విన్న దాచి ఉంచ